श्रीहरये नमः श्रीहरये नमः श्रीहरये नमः अथ अष्टादशसर्गः रावणागमनं तथा विप्रेक्षमाणस्य वनं पुष्पितपादपं विचिन्वतश्च वैदेहीं किञ्चिच्चेशा निशाभवत् षडङ्गवेदविदुषां क्रतुप्रवरयाजिनां शुश्राव ब्रह्मघोषांश्च विरात्रे ब्रह्मरक्षसाम् रक्षसाम् अत मङ्गलवादित्रैः शब्दैः श्रोत्रमनोहरैः प्राबुध्यत महाबलः महा विबुध्यतु यथा कालं राक्षसेन्द्रः प्रतापवान् षष्ठमाल्यां वरदरो वैदेही भृशं नियुक्तस्तस्यं च मदने न मदोत्कटः न सतं राक्षसः कामं शशाकात्मनि गूहितुं स सर्वाभरणैर्युक्त्वा बिभ्रच्छ्रियमनुत्तमां तां नगैर्बहुभिर्जुष्टां सर्वपुष्पफलोपगैः पुष्करिणीभिश्च नानापुष्पोपशोभितां सदा मदैश्च विहहैर्विचित्रां परमाद्भुतैः इहा मृगैश्च विविधैर् जुष्टां दृष्टिमनोहरैः सम्प्रेक्षमानश्च मणिकाञ्चनतोरणाः नानामृगणकीर्णां पलैः प्रपतितैर्व्रताम् अशोकवनिकामेव प्राविशत्सन्ततद्रुमाम् अङ्गनाश्यतमात्रं तु ं व्रजन्तं मनोव्रजन् महेन्द्रमिव पौलस्त्यं देवगन्धर्वयोषितः दीपिकाः कञ्चनिः जगृहुस्तत्र योषितः वालव्यजनहस्ताश्च तालवृन्दानि चापराः काञ्चनैरभिभृङ्गारैर्जगृहुस्सलिलमग्रतः मण्डलाग्राः वृषीश्चैव गृह्याण्यः पृष्टतो ययुः काचित् रत्नमयीं स्थालीं पूर्णां पाणस्य भामिनी दक्षिणा दक्षिणेनैव तथा जग्राहपाणिना राजहंसप्रतिकाशं छत्रं पूर्णसशिप्रभं सशिप्रभं सौवर्णदण्डमपरा गृहीत्वा पृष्ठतो ययो निद्रामदपरीताक्ष रावणस्योत्तमा स्त्रियः अनुजग्मुः वीरं गणं विद्युल्लता व्याविद्धहारकेयूराः सममृदितवर्णकाः समागलितकेशान्ताः समा सश्वेदवदनस्तथा गुर्णन्त्यो मदशेषेन निद्रया च शुभाननाः श्वेदक्लिष्टाङ्गकुसुमाः सुमाल्याकुलमूर्धजाग प्रयान्तं नैरृतपतिं नार्यो मदिरलोचनाः बहुमाना च कामा च प्रियाः भार्यास्तमन्वयुः स च कामपरादीनः पतिस्तासा महाबलः सीतासक्तमनामन्दो मदोञ्चितगतिर्बभौ ततः काञ्चीनिनादं च नूपुराणां च निस्वनं शुश्रावप परमस्त्रीणां स कपिर् मारुतात्मजः तं च प्रतिमकर्माणम् अचिन्त्य बलपौरुषं द्वारदेशमनुप्राप्तं ददर्श हनुमान् कपिः का दीपिकाभिरणे काभिः समन्तादवभासितं गन्धतैलावसिक्ताभिः कामदर्पमदैर्युक्तम् जिह्मत्तां रायते क्षणं समक्षमिव कन्दर्पम् अपविद्दशरासनं मदितामृतपेनाभम् अरजो वस्त्रमुत्तमं सलीलमनुकर्षन्तं विमुक्तं सक्तमङ्गदे तं पत्रविटपेलीनः पत्रपुष्पगणावृतः समीपमुपसङ्क्रान्तं निध्यातुमुपचक्रमे अवेक्षमाणस्तु ततो दर्शकपिकुञ्जरख रूपयौवनसम्पन्ना रावणस्य वरस्त्रियः ताभिः परिवृतो राजा सुरूपाभिर्मघा तन्मृहद्विजस्सं गुष्टं प्रविष्टः प्रमदावनं क्षीभो विचित्राभरणः शङ्कुकर्णो महाबलः तेन विश्रवसः पुत्रः सदृष्टो राक्षसो दीपः वृतःपरमनारीभिः ताराभिरिवचन्द्रमाः तं महातेजाः तेजोवन्तं महाकपिः रावणोऽयं महाबाहुर् इति सञ्चिन्त्य वानरः सोऽयमेव पुराशेते पुरमध्ये गृहोत्तमे अवप्लुतो महातेजाः हनुमान् मारुतात्मजः स तथाप्युग्रतेजाः सन् निर्दूतस्तस्य तेजसा पत्र गुल्मान्तरे सक्त्वा हनुमान् संवृद्धोऽभवत् सतामसितके शान्तां रिदृक्षुरसितापाङ्गाम् उपावर्तत रावणः इत्यार्षे श्रीमद् रामायणे वाल्मीकिये आदिकाव्ये चतुर्विंशतिसहस्रिकायां संहितायां सुन्दरकाण्डे रावण आगमनं नाम अष्टादशसर्गः